कर्मस्तुति पञ्चवक्त्रं जटाजूटं पञ्चादशविलोचनं सद्यो जाताननं श्वेतं वामदेवन्तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिनं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकासं सर्वजीवदयापरं देवदेवं महादेवं विश्वकर्मजगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेम् अभीसितार्दसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरं देवं सर्वावग्नाविवर्जितम् आहुं प्रजानां भक्तानाम् अत्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्महिताय च ॐ विश्वकर्माय नमः